ॐ गणेश्वराय नमः। ॐ गणक्रीडाय नमः। ॐ गणनाथाय नमः। ॐ गणाधिपाय नमः। ॐ एकदंशाय नमः। ॐ वक्रतुण्डाय नमः। ॐ गजवक्त्राय नमः। ॐ महोदराय नमः। ॐ लम्बोदराय नमः। ॐ धूम्रवर्णाय नमः। ॐ विकटाय नमः। ॐ विघ्ननायकाय नमः। ॐ सुमुखाय नमः। ॐ दुर्मुखाय नमः। ॐ बुद्धाय नमः। ॐ विघ्नराजाय नमः। ॐ गजाननाय नमः। ॐ भीमाय नमः। ॐ प्रमोदाय नमः। ॐ आमोदाय नमः। ॐ सुरानन्दाय नमः। ॐ मदोत्कटाय नमः। ॐ हेरम्बाय नमः। ॐ शम्बराय नमः। ॐ शम्भवे नमः। ॐ लम्बकर्णाय नमः। ॐ महाबलाय नमः। ॐ नन्दनाय नमः। अलम्पटाय नमः। ॐ अभीरवे नमः। ॐ मेघनादाय नमः। ॐ गणजयाय नमः। ॐ विनायकाय नमः। ॐ विरूपाक्षाय नमः। ॐ धीराय नमः। ॐ सूराय नमः। ॐ वरप्रदाय नमः। ॐ महागणपतये नमः। ॐ बुद्धिप्रियाय नमः। ॐ क्षिप्रप्रसादनाय नमः। ॐ रुद्रप्रियाय नमः। ॐ गणाध्यक्षाय नमः। ॐ उमापुत्राय नमः। ॐ अगणाशनाय नमः। ॐ कुमाराय नमः। ॐ गुरवे नमः। ॐ ईशानपुत्राय नमः। ॐ मूषकवाहनाय नमः। ॐ सिद्धिप्रियाय नमः। ॐ सिद्धिपतये नमः। ॐ सिद्धये नमः। ॐ सिद्धिविनायकाय नमः। ॐ अविघ्नस्तुम्बुराय नमः। ॐ सिंहवागनाय नमः। ॐ मोहिनीप्रियाय नमः। ॐ कङ्कटाय नमः। ॐ राजपुत्राय नमः। ॐ शालकाय नमः। ॐ संमिताय नमः। ॐ अमिताय नमः। ॐ कूष्माण्डशामसम्भूतये नमः। ॐ दुर्जयाय नमः। ॐ धुर्जयाय नमः। ॐ जयाय नमः। ॐ भूपतये नमः। ॐ भुवनपतये नमः। ॐ भुवनां पतिव्रिये नमः। ॐ विश्वकर्ताय नमः। ॐ विश्वमुखाय नमः। ॐ विश्वरूपाय नमः। ॐ निधये नमः। ॐ घृणये नमः। ॐ कवये नमः। ॐ कवीनानुर्षभो नमः। ॐ ब्रह्मणाय नमः। ॐ ब्रह्मणस्पतये नमः। ॐ ज्येष्ठराजाय नमः। ॐ निधिपतये नमः। ॐ निधिप्रियपतये नमः। ॐ प्रियाय नमः। ॐ हिरण्यमयाय नमः। ॐ पुरान्ताय नमः। ॐ स्थाय नमः। ॐ सूर्यमण्डलमध्यमाय नमः। ॐ कराहितध्वस्तसिन्धुसलिलाय नमः। ॐ पूषदन्तवितये नमः। ॐ उमाङ्ककेलीकुतकये नमः। ॐ मुक्तिदाय नमः। ॐ कुलपालनाय नमः। ॐ किरीटये नमः। ॐ कुण्डलये नमः। ॐ वनमालये नमः। ॐ मनोमयाय नमः। ॐ वैमुख्यहतदैत्यश्रिये नमः। ॐ पादाहतिजितक्षितये नमः। ॐ सद्योजातस्वर्णमुञ्जमेखलये नमः। ॐ दुर्निमितहतये नमः। ॐ दुःस्वप्नहृतये नमः। ॐ प्रसहनाय नमः। ॐ गुणिये नमः। ॐ नादप्रतिष्ठिताय नमः। ॐ सुरूपाय नमः। ॐ सर्वनेत्रादिवासाय नमः। ॐ वीरासनाश्रयाय नमः। ॐ पीताम्बराय नमः। ॐ खण्डरदये नमः। ॐ खण्डेन्दुकृतशेषराय नमः। ॐ चित्राङ्काय नमः। ॐ श्यामदर्शनाय नमः। ॐ बालचन्द्राय नमः। ॐ चतुर्भुजाय नमः। ॐ योगादीपाय नमः। ॐ तारकस्ताय नमः। ॐ पुरुषाय नमः। ॐ गजकर्णकाय नमः। ॐ गणाधिराजाय नमः। ॐ विजयास्थिराय नमः। ॐ गजपतिध्वजये नमः। ॐ देवदेवाय नमः। ॐ स्मरप्राणदीपकाय नमः। ॐ वायुकीलकाय नमः। ॐ विपश्चिद्दूरतये नमः। ॐ नादोन्नादभिन्नबालहकाय नमः। ॐ वराहरदनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ व्याघ्रजिनाम्बराय नमः। ॐ इच्छाशक्तिधराय नमः। ॐ देवत्राताय नमः। ॐ दैत्यविमर्दनाय नमः। ॐ शम्भुवक्त्रोद्भवाय नमः। ॐ शम्भुकोपहाय नमः। ॐ शम्भुहास्यभुवे नमः। ॐ शम्भुतेजाय नमः। ॐ शिवाशोकहारये नमः। ॐ गौरीसुखवहाय नमः। ॐ उमाङ्गमलजो नमः। ॐ गौरीतेजो भुवे नमः। ॐ स्वर्दुमी भवाय नमः। ॐ यज्ञकाय नमः। ॐ महानादाय नमः। ॐ गिरिवर्ष्माय नमः। ॐ सुमाननाय नमः। ॐ सर्वात्माय नमः। ॐ सर्वदेवात्माय नमः। ॐ ब्रह्ममूर्धाय नमः। ॐ ककुपश्रुतये नमः। ॐ ब्रह्माण्डकुम्भशिद्वयोमबालाय नमः। ॐ सत्यशिरोरुहाय नमः। ॐ जगज्जनमलयोन्मेष अग्नयोर्कसोमधृगे नमः। ॐ गिरीन्द्रोकरधो नमः। ॐ धर्माधर्मोष्ठाय नमः। ॐ समबृंहिते नमः। ॐ ग्रहक्षदर्शने नमः। ॐ वाणीजिह्वाय नमः। ॐ वासवनासिकाय नमः। ॐ कुलाचलांसाय नमः। ॐ सोमार्कघण्टाय नमः। ॐ रुद्रशिरोधरये नमः। ॐ नदीनदभुजये नमः। ॐ सर्पाङ्गलीकाय नमः। ॐ तारकानखाय नमः। ॐ भ्रूमध्यसंस्थितकरये नमः। ॐ ब्रह्मविद्यामदोत्कटाय नमः। ॐ व्योमनाभये नमः। ॐ श्रीहृदयाय नमः। ॐ मेरुपृष्ठाय नमः। ॐ अर्णबोधरये नमः। ॐ कुक्षिस्तयक्षगन्धर्वाय नमः। ॐ रक्षकिन्नरमानुषाय नमः। ॐ पृथ्वीकटये नमः। ॐ सृष्टिलिङ्गाय नमः। ॐ शैलोरुधर्जानुकाय नमः। ॐ पातालजङ्गाय नमः। ॐ मुनिपात्कालाङ्गुष्ठस्त्रियेदनुवे नमः। ॐ ज्योतिर्मण्डलललाङ्गलाय नमः। ॐ हृदयालनानिश्चलाय नमः। ॐ हृत्पद्मकर्णिकाशालिवियत्केलिसरोवराय नमः। ॐ सद्रभक्तध्याननिगढाय नमः। ॐ पूजाबारिनिवारिताय नमः। ॐ प्रतापये नमः। ॐ कश्यपसुतये नमः। ॐ गणपाय नमः। ॐ विष्टपाय नमः। ॐ बलये नमः। ॐ यशस्वये नमः। ॐ धार्मिकाय नमः। ॐ स्वोजाय नमः। ॐ प्रथमाय नमः। ॐ प्रथमेश्वराय नमः। ॐ चिन्तामणिदीपपतये नमः। ॐ कल्पद्रुमवनालयाय नमः। ॐ रत्नमण्डपमध्यस्थाय नमः। ॐ रत्नसिंहासनाश्रयाय नमः। ॐ तीव्रशिरोदृघृतपदये नमः। ॐ ज्वालिनी मौलिलालिताय नमः। ॐ नन्दानन्दितपीठश्रीभर्गोदाभूषितासनाय नमः। ॐ सकामदायिनी पीठाय नमः। ॐ स्फुरदुग्रासनाश्रयाय नमः। ॐ तेजोवतिशिरोरत्नाय नमः। ॐ सत्यनित्यात्मसंसिताय नमः। ॐ सविघ्ननाशिनी पीठाय नमः। ॐ सर्वशक्त्यम्बुजाश्रयाय नमः। ॐ लिपिपद्मासनधारावाय नमः। ॐ वह्निगामत्रयाश्रयाय नमः। ॐ उन्नतप्रबोधाय नमः। ॐ गूढगुल्फाय नमः। ॐ संवृतपार्ष्णिकाय नमः। ॐ पीनजङ्गे नमः। ॐ श्लिष्टिसजानुबे नमः। ॐ स्थूलोरुहाय नमः। ॐ प्रोन्नमकटये नमः। ॐ प्रोणमत्कटये नमः। ॐ निम्ननाभये नमः। ॐ स्थूलकुक्ष्याय नमः। ॐ पीनभक्षाय नमः। ॐ बृहद्भुजाय नमः। ॐ पीनस्कन्धाय नमः। ॐ कम्बुकण्ठये नमः। ॐ लम्बोष्ठाय नमः। ॐ लम्बनासिकाय नमः। ॐ भग्नवामरदस्तुङ्गसत्यदन्ताय नमः। ॐ महाहनवे नमः। ॐ हस्वनेत्रत्रयाय नमः। ॐ शूर्पकर्णाय नमः। ॐ निबिडमस्तकाय नमः। ॐ स्तवकाकारकुम्भाघ्राय नमः। ॐ रत्नमौलिनिरङ्कुशाय नमः। ॐ सर्पाहारकटिसूत्राय नमः। ॐ सर्पयज्ञोपवीतबाणाय नमः। ॐ सर्पकोटीरकटकाय नमः। ॐ सर्पगैवेयकाङ्गदाय नमः। ॐ सर्पकक्ष्योधारबन्धाय नमः। ॐ सर्पराजोत्तरीयकाय नमः। ॐ रक्ताय नमः। ॐ रक्ताम्बरधराय नमः। ॐ रक्तमाल्यविभूषणाय नमः। ॐ रक्तेक्षणाय नमः। ॐ रक्तकराय नमः। ॐ रक्ताल्बोण्टपल्लवाय नमः। ॐ श्वेताय नमः। ॐ श्वेताम्बराय नमः। ॐ श्वेतमाल्यविभूषणाय नमः। ॐ श्वेतातपत्ररुचिराय नमः। ॐ श्वेतचामरबीजिताय नमः। ॐ सर्वावयवाय नमः। ॐ सम्पूर्णाय नमः। ॐ सर्वलक्षणलक्षिताय नमः। ॐ सर्वाभरणशोभाढ्याय नमः। ॐ सर्वशोभासमन्विताय नमः। ॐ सर्वबलमङ्गलमाङ्गल्याय नमः। ॐ सर्वकारणकारणाय नमः। ॐ सर्वदैवकराय नमः। ॐ साङ्ग्याय नमः। ॐ बीजापूराय नमः। ॐ गदाधराय नमः। ॐ इक्षुचापधराय नमः। ॐ शूलये नमः। ॐ चक्रपाणये नमः। ॐ सरोजभूताय नमः। ॐ पाशीभूतोत्पलाय नमः। ॐ शालीमञ्जरी स्वदन्तभूताय नमः। ॐ कल्पवल्लीधराय नमः। ॐ विश्वाभयदैककराय नमः। ॐ वशये नमः। ॐ अक्षमालाधराय नमः। ॐ ध्यानमुद्राबाणाय नमः। ॐ उद्गारायुधाय नमः। ॐ पूर्णपात्रये नमः। ॐ कम्बूधराय नमः। ॐ विदूतालीसमुद्रकाय नमः। ॐ मातुलिङ्गधरश्च्युतकालिकाभूताय नमः। ॐ कुटारबाणाय नमः। ॐ पुस्तकरस्तस्वर्णघटये नमः। ॐ पूर्णरत्नाभिवर्षकाय नमः। ॐ भारतीसुन्दरीनाथाय नमः। ॐ विनायकरतिप्रियाय नमः। ॐ महालक्ष्मीप्रियतमाय नमः। ॐ सिद्धलक्ष्मीमनोरमाय नमः। ॐ रमारमेशपूर्वाङ्गाय नमः। ॐ दक्षिणो मामहेश्वराय नमः। ॐ महिवराह वामाङ्गाय नमः। ॐ रतिकन्दर्पवशिवाय नमः। ॐ आमोददमोदजननाय नमः। ॐ सप्रमोदाय नमः। ॐ प्रमोदनाय नमः। ॐ समेधितसमृद्ध्याय नमः। ॐ श्रीऋषियाय नमः। ॐ सिद्धिप्रवर्तकाय नमः। ॐ दत्तसौमुख्याय नमः। ॐ शुमुखाय नमः। ॐ कान्तिकन्दालिताश्रयाय नमः। ॐ मदनावत्याश्रितङ्ग्रियाय नमः। ॐ कृतधौर्मुख्यदुर्मुखाय नमः। ॐ विघ्नसम्पल्लभोषज्ञाय नमः। ॐ सोमेन्नद्रमदध्रवाय नमः। ॐ विघ्नकृतिघ्नचरणाय नमः। ॐ द्राविणीये नमः। ॐ शक्तिसत्कृताय नमः। ॐ तीव्राप्रसन्ननयनाय नमः। ॐ ज्वालिनीपालितैकदृके नमः। ॐ मोहिनी मोहिनाय नमः। ॐ भोगदायिने नमः। ॐ कान्तिमण्डिताय नमः। ॐ कामिनीकान्तभक्त्राय नमः। ॐ राधिष्ठितवसुन्दराय नमः। ॐ वसुन्दरामन्धोन्नताय नमः। ॐ महाशङ्काय नमः। ॐ निधिप्रभवे नमः। ॐ नमद्दसुमतीमौलये नमः। ॐ महापद्मनिधिप्रभवे नमः। ॐ सर्वसद्गुरुसंसेव्याय नमः। ॐ शोचिष्कहृदयाश्रयाय नमः। ॐ ईशानमूर्ताय नमः। ॐ देवेन्द्रशिखाय नमः। ॐ पवननन्दनाय नमः। ॐ अग्रप्रत्यग्रणयनयो नमः। ॐ दिव्यास्त्राणां नमः। ॐ प्रयोगवितये नमः। ॐ ऐरावतादये नमः। ॐ ऐरावतादि सर्वाशाभरणाय नमः। ॐ भरणप्रियाय नमः। ॐ वाज्रदस्त्रपरिवाराय नमः। ॐ गजचण्डसमाश्रयाय नमः। ॐ जया जय परिवाराय नमः। ॐ विजया विजयावहाय नमः। ॐ अजितार्चितपादाम्बुजाय नमः। ॐ नित्यानित्यावतंसिताय नमः। ॐ विलासिनीकृतोल्लासाय नमः। ॐ शौण्डिये नमः। ॐ सौन्दर्यमण्डिताय नमः। ॐ अनन्तानन्ताय नमः। ॐ सुखदाय नमः। ॐ सुमङ्गलसुमङ्गलाय नमः। ॐ इच्छाशक्तये नमः। ॐ ज्ञानशक्तये नमः। ॐ क्रियाशक्तये नमः। ॐ निषेविताय नमः। ॐ सुभगाश्रितपदाय नमः। ॐ ललिता ललिताश्रयाय नमः। ॐ कामिनी कामनाय नमः। ॐ काममालिनाय नमः। ॐ केलये नमः। ॐ लालिताय नमः। ॐ सरस्वत्याश्रयाय नमः। ॐ गौरीनन्दनाय नमः। ॐ श्रीनिकेतनाय नमः। ॐ गुरुगुप्तपदाय नमः। ॐ वाचसिद्धाय नमः। ॐ वागीश्वरीपतये नमः। ॐ नलिनीकामुकाय नमः। ॐ वामारामाय नमः। ॐ ज्येष्ठामनोरमाय नमः। ॐ रौद्रीमुद्रितपादाब्जाय नमः। ॐ अम्बीजस्तुङ्गशिक्तताय नमः। ॐ विश्वादिजननत्राणाय नमः। ॐ स्वाहाय नमः। ॐ शक्तये नमः। ॐ सकीलकाय नमः। ॐ अमृताब्धिकृतवासाय नमः। ॐ मदघूर्णितलोचनाय नमः। ॐ उच्छिष्टगणाय नमः। ॐ उच्छिष्टगणेशाय नमः। ॐ गणनायकाय नमः। ॐ सार्वकलिकससिद्धाय नमः। ॐ नित्यशैवो दिगम्बराय नमः ॐ अनपायो अनन्तदुष्टिदार्य नमः ॐ प्रमेयो अजरामराय नमः ॐ अनाबिलो नमः ॐ अप्रतिरताय नमः ॐ आच्युतोऽमृतमक्षरमाय नमः ॐ अप्रतक्रियाय नमः ॐ अक्षयाय नमः ॐ अजेयाय नमः ॐ अनाधाराय नमः ॐ अनामयाय नमः ॐ अमलाय नमः ॐ अमोघसिद्धाय नमः ॐ द्वैतमघोराय नमः ॐ अप्रमितनानाय नमः ॐ आनाकाराब्धयाय नमः ॐ भूम्यग्निबलाग्नाय नमः ॐ अव्यक्तलक्षणाय नमः ॐ आधारपीठाय नमः ॐ आधाराय नमः ॐ आधाराधेयवर्जिताय नमः ॐ आकुकेतनाय नमः ॐ आशापूरकाय नमः ॐ आकुमहारताय नमः ॐ इक्षुसागरमध्यस्थाय नमः ॐ इक्षुभक्षणलालसाय नमः ॐ इक्षुचापातिरेकाय नमः ॐ श्रीरिक्षुचापाय नमः ॐ निषेविताय नमः ॐ इन्द्रगोपसमनाय नमः ॐ श्रीरिन्द्रनीलाय नमः ॐ समद्युतये नमः ॐ इन्दीवरदलश्यामाय नमः ॐ इन्दुमण्डलाय नमः ॐ निर्मलाय नमः ॐ इद्मप्रियाय नमः ॐ इडाभागाय नमः ॐ इराधामेन्दिराप्रियाय नमः ॐ इक्षवाकुविघ्नविध्वंसये नमः ॐ इति कर्तव्यतेप्सिताय नमः ॐ ईशानमौलिरोशनाय नमः ॐ ईशानसुताय नमः ॐ इतिहाय नमः ॐ ईशानत्रयकल्पान्ताय नमः ॐ इहामात्रविवर्जिताय नमः ॐ उपेन्द्राय नमः ॐ उडुबृन्मौलये रुण्डेरकपलिप्रियाय नमः ॐ उन्नताननाय नमः ॐ उत्तुङ्गाय नमः ॐ उदारत्रिजाग्रग्नये नमः ॐ ऊर्जस्मानुष्मलपदये नमः ॐ ऊहापोहदूरासदाय नमः ॐ ऋग्यजुस्सामसम्भूतये नमः ॐ रिद्धिसिद्धिप्रवर्तकाय नमः ॐ ऋजुचितैकसुलभाय नमः ॐ ऋणत्रयविमोचकाय नमः ॐ लुप्नविघ्नस्वभक्तानां पतये नमः ॐ लुप्तशक्तिसुरद्धिदासमाय नमः ॐ लुप्तश्रीविमूर्खार्चानां नमः ॐ लुता विस्फोटनाशनाय नमः ॐ एकारपीठमध्यस्थाय नमः ॐ एकपादकृतासनाय नमः ॐ एजिताखिल दैत्याय नमः ॐ क्षीरेदिताखिल संश्रयाय नमः ॐ ऐश्वर्यनिधिरैश्वर्याय नमः ॐ मैहिकामुष्मिकप्रदाय नमः ॐ ऐरम्बमदसमोन्मेषाय नमः ॐ ऐरावताय नमः ॐ निबाननाय नमः ॐ ओंकारवाचये नमः ॐ ओंकाराय नमः ॐ ओजस्मानेशधिपतये नमः ॐ औदार्यनिधये नमः ॐ औद्धृत्यदूर्याय नमः ॐ औन्नत्यनिरस्मनाय नमः ॐ अङ्कुशाय नमः ॐ सुरनागानामङ्कुशाय नमः ॐ सुरविद्वसामाय नमः ॐ असमस्तविसर्गान्तपदेशाय नमः ॐ परिकीर्तिताय नमः ॐ कमण्डलूधराय नमः ॐ कल्पाय नमः ॐ कपर्दये नमः ॐ कलबाननाय नमः ॐ कर्मसाक्षये नमः ॐ कर्मकर्ताय नमः ॐ कर्माकर्मफलप्रदाय नमः ॐ कदम्बगोलकाकाराय नमः ॐ कूष्माण्डाय नमः ॐ गणनायकाय नमः ॐ कारुण्यदेहाय नमः ॐ कपिलाय नमः ॐ कतकाय नमः ॐ कटिसूत्रभृताय नमः ॐ सर्वे खड्गप्रियाय नमः ॐ खड्गान्कान्तास्ताय नमः ॐ खनिर्मलाय नमः ॐ खल्बाटशृङ्गनिलयाय नमः ॐ खड्बाङ्गाय नमः ॐ खदुरासदाय नमः ॐ गुणाढ्याय नमः ॐ गहनाय नमः ॐ गस्ताय नमः ॐ गद्यपद्यसुधार्णवाय नमः ॐ गद्यगानप्रियाय नमः ॐ गर्जाय नमः ॐ गीतगीर्वाणाय नमः ॐ पूर्वजाय नमः ॐ गुह्यचारतये नमः ॐ गुह्याय नमः ॐ गुह्यगमाय नमः ॐ निरूपिताय नमः ॐ गुहाशयाय नमः ॐ गुहाधिस्थाय नमः ॐ गुरुगभ्यो नमः ॐ गुरोर्गुरवे नमः ॐ घण्टागर्गरकामालये नमः ॐ घटकुम्भाय नमः ॐ घटोदराय नमः ॐ चण्डचण्डेश्वराय नमः ॐ सुहृच्चण्डीशचण्डाय नमः ॐ चण्डविक्रमाय नमः ॐ चराचरपतये नमः ॐ चिन्तामणये नमः ॐ चर्पणलालसाय नमः ॐ छन्दश्चन्दाय नमः ॐ वपुश्चन्दाय नमः ॐ दुर्लक्ष्यचन्दविग्रहाय नमः ॐ जगद्योनये नमः ॐ जगत्साक्षिये नमः ॐ जगदीशाय नमः ॐ जगन्मयाय नमः ॐ जपो जपपराय नमः ॐ जप्याय नमः ॐ जिह्वासिंहासनप्रभवे नमः ॐ जलज्ज्वलल्ल जद्यानझङ्कारये नमः ॐ भ्रमराकुलाय नमः ॐ डङ्कारस्वारसंरसावष्ट। कारीमणिनूपुराय नमः ॐ तद्वयी पल्लवान्ताय नमः ॐ सर्वमन्त्रैकाय नमः ॐ सिद्धिदाय नमः ॐ डिण्डिमुण्डाय नमः ॐ डाकिनीशाय नमः ॐ डामराय नमः ॐ डिण्डिमप्रियाय नमः ॐ डक्कानिनादमुदिताय नमः ॐ डौकाय नमः ॐ डुण्डिविनायकाय नमः ॐ तत्त्वानां परं तत्त्वाय नमः ॐ तत्त्वपदनिरूपिताय नमः ॐ तारकान्तरसंस्थानाय नमः ॐ तारकाय नमः ॐ तारकान्तकाय नमः ॐ स्थाणुस्थाणुप्रियाय नमः ॐ स्थाताय नमः ॐ स्थावराय नमः ॐ जङ्गमजङ्गत्ताय नमः ॐ दक्षयज्ञप्रमथनाय नमः ॐ दाताय नमः ॐ दानवमोगणाय नमः ॐ दयाबाणाय नमः ॐ दिव्यविभवे नमः ॐ दण्डप्रचण्डनायकाय नमः ॐ दन्तप्रभिन्नाभ्रमाळोय नमः ॐ दैत्यवारणधारणाय नमः ॐ दंष्टालग्नद्विपकटाय नमः ॐ देवार्तनृगजाकृतये नमः ॐ धनधान्यपतिर्धन्ये नमः ॐ धनदाय नमः ॐ धरणीधराय नमः ॐ ध्यानैक्यप्रकटाय नमः ॐ ध्यायाय नमः ॐ ध्यानं ध्यानपरायणाय नमः ॐ नन्द्याय नमः ॐ नन्दिप्रियाय नमः ॐ नादाय नमः ॐ नादमध्यप्रतिष्ठिताय नमः ॐ निष्कलाय नमः ॐ निर्मलाय नमः ॐ नित्याय नमः ॐ नित्यानित्याय नमः ॐ निरामयाय नमः ॐ परं व्योमाय नमः ॐ परं धामाय नमः ॐ परमात्माय नमः ॐ परं पदाय नमः ॐ परात्पराय नमः ॐ पशुपतये नमः ॐ पशुपाशविमोचकाय नमः ॐ पूर्णानन्दाय नमः ॐ परानन्दाय नमः ॐ पुराणपुरुषोत्तमाय नमः ॐ पद्मप्रसन्नाननाय नयनाय नमः ॐ प्रणताज्ञानमोचनाय नमः ॐ प्रमाणप्रत्यातीताय नमः ॐ प्रणतार्तिनिवारणाय नमः ॐ फलहस्तफणिपतये नमः ॐ भेत्कारफणीतप्रिये नमः ॐ बाणचिताङ्गग्रीयुगलो नमः ॐ बालकेलिकुतूहलाय नमः ॐ ब्रह्माय नमः ॐ ब्रह्मार्चितपदाय नमः ॐ ब्रह्मचार्ये नमः ॐ बृहस्पतये नमः ॐ ब्रह्मोत्तमाय नमः ॐ ब्रह्मपराय नमः ॐ ब्राह्मण्ये नमः ॐ ब्रह्मवित्प्रियाय नमः ॐ ब्रह्मनादाग्राय नमः ॐ चीत्काराय नमः ॐ ब्रह्माण्डाबलिमेकलाय नमः ॐ वृक्षे पददत्तये नमः ॐ लक्ष्मीगोपाय नमः ॐ भर्गोपाय नमः ॐ भद्राय नमः ॐ भयापहाय नमः ॐ भगवानाय नमः ॐ भक्तिसुलभाय नमः ॐ भूतिदाय नमः ॐ भूतिभूषणाय नमः ॐ भव्याय नमः ॐ भूतालयाय नमः ॐ भोगदाताय नमः ॐ भ्रूमध्यगोचराय नमः ॐ मन्त्राय नमः ॐ मन्त्रपतिर्मन्त्राय नमः ॐ मदमतमनोरमाय नमः ॐ मेकलाबाणाय नमः ॐ मन्दगतये नमः ॐ मतिमत्कमलेक्षणाय नमः ॐ महाबलाय नमः ॐ महावीर्याय नमः ॐ महाप्राणाय नमः ॐ महामनाय नमः ॐ यज्ञाय नमः ॐ यज्ञपतये नमः ॐ यज्ञगोप्ताय नमः ॐ यज्ञफलप्रदाय नमः ॐ यशस्कराय नमः ॐ योगगम्याय नमः ॐ याज्ञिकाय नमः ॐ याजकप्रियाय नमः ॐ रसाय नमः ॐ रसप्रियाय नमः ॐ रम्याय नमः ॐ रञ्जकाय नमः ॐ रावणार्चिताय नमः ॐ रक्षाय नमः ॐ रक्षाकराय नमः ॐ रत्नगर्भाय नमः ॐ गजसुखप्रदाय नमः ॐ लक्ष्याय नमः ॐ लक्ष्यप्रदाय नमः ॐ लक्ष्याय नमः ॐ लक्षस्थाय नमः ॐ लड्डूकप्रियाय नमः ॐ लाणप्रियाय नमः ॐ लास्यप्रियाय नमः ॐ लाभकृल्लोकविश्रुताय नमः ॐ वरेण्याय नमः ॐ वह्निवदनाय नमः ॐ वन्द्याय नमः ॐ वेदान्तगोचराय नमः ॐ विकर्ताय नमः ॐ विश्वतचक्षुवे नमः ॐ विदाताय नमः ॐ विश्वतोमुखाय नमः ॐ वामदेवाय नमः ॐ विस्मनेताय नमः वज्री वज्रनिवारणाय नमः ॐ विश्वबन्धनाय नमः ॐ विष्कम्बाधाराय नमः ॐ विश्वेश्वराय नमः ॐ प्रभवे नमः ॐ सप्तब्रह्माय नमः ॐ शब्दब्रह्माय नमः ॐ शमप्राप्याय नमः ॐ शम्भुशक्तये नमः ॐ गणेश्वराय नमः ॐ सहस्ताय नमः ॐ शिखाग्रनिलयाय नमः ॐ शरण्याय नमः ॐ शिखरीश्वराय नमः ॐ षड्ऋतुकुसुमस्रग्भये नमः ॐ षडाधाराय नमः ॐ षडक्षराय नमः ॐ संसारवैद्याय नमः ॐ सर्वज्ञाय नमः ॐ सर्वपेशजभेषसाय नमः ॐ सृष्टिस्थितिलयक्रीडाय नमः ॐ सुरकुञ्जरवेदनाय नमः ॐ सिन्दूरितमहाकुम्भाय नमः ॐ सदसद्व्यक्तिदायकाय नमः ॐ साक्षये नमः ॐ समुद्रमन्थनाय नमः ॐ स्वयं संवेद्याय नमः ॐ स्वदक्षिणाय नमः ओं स्वतन्त्रयाय नमः ओं सत्यसङ्कल्पाय नमः ओं सामगानरतयाय नमः ओं सुखये नमः ओं हंसाय नमः ओं हस्तिपिशाचक्षिचो नमः ओं हवनाय नमः ओं हव्यकन्यभृकाय नमः ओं हव्याय नमः ओं ऋतप्रियाय नमः ओं हर्षाय नमः ओं हल्लेकामन्त्रमध्यगाय नमः ओं क्षेत्राधिपाय नमः ओं क्षमाभर्ताय नमः ओं क्षमापरपरायणाय नमः ओं क्षिप्रक्षेमकराय नमः ओं क्षेमानन्दाय नमः ओं श्रोणिये नमः ओं सुरद्रुमाय नमः ओं धर्मप्रदाय नमः ओं अर्थदाय नमः ओं कामदाताय नमः ओं सौभाग्यवर्धनाय नमः ओं विद्याप्रदाय नमः ओं विभवदाय नमः ओं मुक्तिमुक्तिफलप्रदाय नमः ओं विभरूप्यकराय नमः ओं वीराय नमः ओं श्रीप्रदाय नमः ओं विजयप्रदाय नमः ओं सर्ववश्यकराय नमः ओं गर्भदोषहराय नमः ओं पुत्रपौत्रदाय नमः ओं मेघादाय नमः ओं कीर्तिदाय नमः ओं शोकहारये नमः ओं दौर्भाग्यनाशनाय नमः ओं प्रतिबाधिमुखस्तम्भाय नमः ओं रुष्टचित्तप्रसादनाय नमः ओं पराविचारशमनाय नमः ओं दुःखभञ्जनकारकाय नमः ओं लवस्तृष्टये नमः ओं कालाकाष्ठाय नमः ओं निमेषतत्परष्ठनाय नमः ओं घटिमुहूर्ताय नमः ओं प्रहाराय नमः ओं दिवाय नमः ओं नक्तमहर्षि समाय नमः ओं पक्षो मासो अयनाय नमः ओं वर्षयुगाय नमः ओं कल्पो महालयाय नमः ओं राशिस्ताराय नमः ओं तिथिर्योगाय नमः ओं वाराय नमः ओं करणमंशकामाय नमः ओं लग्नाय नमः ओं होराय नमः ओं कालचक्राय नमः ओं मेरवे नमः ओं सप्तर्षये नमः ओं ध्रुवाय नमः ओं राहुर्मन्दाय नमः ओं कविर्जीवाय नमः ओं बुधाय नमः ओं भौमाय नमः ओं शशये नमः ओं रवये नमः ओं कालसृष्टये नमः ओं सितिर्विश्वाय नमः ओं स्थावराय नमः ओं जङ्गमचयताय नमः ओं पूरोभोग्न्याय नमः ओं मरुद्वयाय नमः ओं माहकृतये नमः ओं प्रकृतये नमः ओं पुमानाय नमः ओं ब्रह्माय नमः ओं विष्णवे नमः ओं शिवाय नमः ओं रुद्राय नमः ओं ईशशक्तये नमः ओं सदाशिवाय नमः ओं चित्तसा त्रिदशाय नमः ओं पितराय नमः ओं सिद्धाय नमः ओं यक्षाय नमः ओं राक्षसाय नमः ओं किन्नराय नमः ओं साध्याय नमः ओं विद्याधराय नमः ओं भूताय नमः ओं मनुष्यवे नमः ओं पशवे नमः ओं खगाय नमः ओं समुद्राय नमः ओं सरिताय नमः ओं शैलाय नमः ओं भूताय नमः ओं भव्याय नमः ओं भवोद्भवाय नमः ओं साङ्ख्याय नमः ओं पातञ्जलियोगाय नमः ओं पुराणाय नमः ओं श्रुतये नमः ओं स्मृतये नमः ओं वेदाङ्गाय नमः ओं सदाचाराय नमः ओं मीमांसाय नमः ओं न्यायविस्ताराय नमः ओं आयुर्वेदाय नमः ओं धनुर्वेदाय नमः ओं गन्धर्वाय नमः ओं काव्यनाटकाय नमः ओं वैकानसाय नमः ओं भागवताय नमः ओं सात्वताय नमः ओं पाञ्चरात्रकाय नमः ओं शैवाय नमः ओं पाशुपतये नमः ओं कालामुखाय नमः ओं भैरवशासनाय नमः ओं शाक्ताय नमः ओं वैनायकाय नमः ओं शौराय नमः ओं जैनमार्हतसंहिताय नमः ओं सदसद्व्यक्ताय नमः ओं व्यक्ताय नमः ओं सचेतनमचेतनाय नमः ओं बन्धमोक्षाय नमः ओं सुखाय नमः ओं भोगायोगाय नमः ओं सत्यमवार्णर्महाणाय नमः ओं स्वस्ति हूं फटाय नमः ओं स्वदाय नमः ओं स्वाहाय नमः ओं सौमडोद्वषड वषण्णाय नमः ओं ज्ञानाय नमः ओं विज्ञानाय नमः ओं आनन्दाय नमः ओं बोधाय नमः ओं संमित्समाय नमः ओं यमाय नमः ओं एकाय नमः ओं एकाक्षराराधनाय नमः ओं एकाक्षरपरायणाय नमः ओं एकाग्रधीराय नमः ओं एकवीराय नमः ओं एकानेकस्वरूपधृकाय नमः ओं द्विरूपाय नमः ओं द्विभुजाय नमः ओं दयाक्षाय नमः ओं द्विरदाय नमः ओं दीपरक्षकाय नमः ओं द्वैमातुराय नमः ओं द्विवदनाय नमः ओं द्वन्द्वातीताय नमः ओं द्वयातिकाय नमः ओं त्रिधामाय नमः ओं त्रिकरस्त्रेताय नमः ओं त्रिवर्गफलदायकाय नमः ओं त्रिगुणात्माय नमः ओं त्रिलोकादये नमः ओं त्रिशक्तये नमः ओं त्रिलोचनाय नमः ओं चतुर्बाहवे नमः ओं चतुर्दन्ताय नमः ओं चतुरात्माय नमः ओं चतुर्मुखाय नमः ओं चतुर्विधोपायमपाय नमः ओं चतुर्वर्णाश्रमाश्रयाय नमः ओं चतुर्विधवचो वृत्तये नमः ओं परिवृत्तिप्रवर्तकाय नमः ओं चतुर्थी पूजनप्रीताय नमः ओं चतुर्थी तिथिसम्भवाय नमः ॐ पञ्चाक्षरात्माय नमः ॐ पञ्चात्माय नमः ॐ पञ्चास्याय नमः ॐ पञ्चकृत्यकृताय नमः ॐ पञ्चाधाराय नमः ॐ पञ्चवर्णाय नमः ॐ पञ्चाक्षरपरायणाय नमः ॐ पञ्चतालाय नमः ॐ पञ्चकराय नमः ॐ पञ्चप्रणवभाविताय नमः ॐ पञ्चब्रह्ममयस्फूर्तये नमः ॐ पञ्चावर्णभारिताय नमः ॐ पञ्चभक्ष्यप्रियाय नमः ॐ पञ्चबाणाय नमः ॐ पंचशिवात्मकाय नमः ॐ षड्गोणपीठाय नमः ॐ षट्चक्रधामाय नमः ॐ षड्ग्रन्थिवेदकाय नमः ॐ षड्भान्तद्भान्तविध्वंसकाय नमः ॐ षड्डूलमहारथाय नमः ॐ षण्मुखाय नमः ॐ षण्मुखभ्राताय नमः ॐ षट्शक्तिपरिवारिताय नमः ॐ षड्भैरवर्गविध्वंसये नमः ॐ षड्बीभयभञ्जनाय नमः ॐ षड्दर्कतुरये नमः ॐ षट्कर्मनिरताय नमः ॐ षडश्रयाय नमः ॐ सप्तपातालचरणाय नमः ॐ सप्तद्वीपोर्मण्डलाय नमः ॐ सप्तस्वर्लोकमुकुटाय नमः ॐ सप्तसप्तितवरप्रदाय नमः ॐ सप्ताङ्गराज्यसुखदाय नमः ॐ सप्तर्षिगणमण्डिताय नमः ॐ सप्तश्छन्दोनिधये नमः ॐ सप्तहोताय नमः ॐ सप्तस्वराश्रयाय नमः ॐ सप्ताब्धिकेलिकासाराय नमः ॐ सप्तमातृनिषेविताय नमः ॐ सप्तच्छन्दो मदपदये नमः ॐ सप्तछन्दोपकप्रभवे नमः ॐ अष्टमूर्तये नमः ॐ ध्येयमूर्तये नमः ॐ अष्टप्रकृतिकारणाय नमः ॐ अष्टाङ्गयोगाय नमः ॐ फलभुवे नमः ॐ अष्टपत्राभुजासनाय नमः ॐ अष्टशक्तये नमः ॐ समुद्रश्रिये नमः ॐ अष्ट ऐश्वर्यप्रदायकाय नमः ॐ अष्टपीठोपपीठाय नमः ॐ श्रिये नमः ॐ अष्टमातृ समावृताय नमः ॐ अष्टभैरवसेव्योष्टाय नमः ॐ वसुबन्द्याय नमः ॐ अष्टमूर्तिवृताय नमः ॐ अष्टचक्रस्फुरन्मूर्तये नमः ॐ अष्टद्रव्यहविप्रियाय नमः ॐ नवनागासनाध्यायाय नमः ॐ नवनित्यानुशासिताय नमः ॐ नवद्वारपुराधाराय नमः ॐ नवाधारनिकेतनाय नमः ॐ नवनारायणाय नमः ॐ स्तुत्याय नमः ॐ नवदुर्गानिषेविताय नमः ॐ नवनाथाय नमः ॐ महानाथाय नमः ॐ नवनागविभूषणाय नमः ॐ नवरत्नविचाङ्गाय नमः ॐ नवशक्तये नमः ॐ शिरोधृताय नमः ॐ दशात्मकाय नमः ॐ दशभुजाय नमः ॐ दशदिक्पतये नमः ॐ वन्दिताय नमः ॐ दशाध्यायाय नमः ॐ दशप्राणाय नमः ॐ दशेन्द्रियनियामकाय नमः ॐ दशाक्षरमहामन्त्राय नमः ॐ दशाशात्यविग्रहाय नमः ॐ एकादशादिविरुदयाय नमः ॐ स्तुत्याय नमः ॐ एकादशाक्षराय नमः ॐ द्वादशोदण्डदोर्दण्डाय नमः ॐ द्वादशान्तनिकेतनाय नमः ॐ त्रयोदशाविधाभिन्नाय नमः ॐ विश्वदेवादिदेवताय नमः ॐ चतुर्देवेन्द्रवरदाय नमः ॐ चतुर्दशमनुप्रभवे नमः ॐ चतुर्दशमहाविद्याय नमः ॐ चतुर्दशजगत्प्रभवे नमः ॐ सामपञ्चदशाय नमः ॐ पञ्चदशी शीतांशु निर्मलाय नमः ॐ षोडशाधारनिलयाय नमः ॐ षोडशस्वरमातृकाय नमः ॐ षोडशान्तपदाभासाय नमः ॐ षोडशेन्तुकलात्मकाय नमः ॐ कलासप्तदशये नमः ॐ सप्तदशाय नमः ॐ सप्तदशाक्षराय नमः ॐ अष्टादशद्वीपपतये नमः ॐ अष्टादशपुराणकृतये नमः ॐ अष्टादशौषधये नमः ॐ सृष्टये नमः ॐ अष्टादशविधिस्मृताय नमः ॐ अष्टादशिप्लिविष्टाय नमः ॐ समष्टिज्ञानाय नमः ॐ कोविदाय नमः ॐ एकविंशपुराणेकाय नमः ॐ विशल्यङ्गुलिपल्लवाय नमः ॐ चतुर्विंशतितत्त्वात्माय नमः ॐ पञ्चविंशाख्याय नमः ॐ पुरुषाय नमः ॐ सप्तविंशति तितारेशाय नमः ॐ सप्तविंशतियोगकृताय नमः ॐ द्वात्रिंशद्भैरवाधीशाय नमः ॐ चतुश्रीसन्महाहृदाय नमः ॐ षट्विंशत्तत्त्वसम्भुत्ये नमः ॐ अष्टत्रिंशत्कलातनवे नमः ॐ नमधे कोणपञ्चाशसन्मये नमः ॐ मरुदर्गनिर्लगाय नमः ॐ पञ्चाशदसरश्रेणये नमः ॐ पञ्चाशद्रुद्रविग्रहाय नमः ॐ पञ्चाशद्विष्णुशक्तिशाय नमः ॐ पञ्चाशन्मातृकालयाय नमः ॐ द्वीपपञ्चशुद्धपर्षेणये नमः ॐ त्रिपष्टयक्षरसंशयाय नमः ॐ चतुष्षष्टि अन्निर्णेताय नमः ॐ चतुष्षष्टिकलानिधये नमः ॐ चतुष्षष्टिमहासिद्धिये नमः ॐ योगिनी वृन्दवन्दिताय नमः ॐ अष्टषष्टये नमः ॐ महातीर्थाय नमः ॐ क्षेत्राय नमः ॐ भैरवाय नमः ॐ वामनाय नमः ॐ चतुर्नवताय नमः ॐ मन्त्रात्माय नमः ॐ पन्नवत्यधिकप्रभवे नमः ॐ सतानन्दाय नमः ॐ सतधृतये नमः ॐ। शतभद्राय तेक्षणाय नमः ॐ शतनीकाय नमः ॐ शतमुखाय नमः ॐ शतधाराधरायुधाय नमः ॐ सहस्रपत्रनिलयाय नमः ॐ सहस्रवनभूषणाय नमः ॐ सहस्रशीर्षा पुरुषाय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपाताय नमः ॐ सहस्रनाम संस्तुत्याय नमः ॐ सहस्राक्षबलापहाय नमः ॐ दशसहस्रपणभुता पणिराजकृतासनाय नमः ॐ अष्टशीतसहस्राणाध्याय नमः ॐ महर्षिश्रोत्रयन्त्रिताय नमः ॐ लक्षाधीशप्रयधार्ये नमः ॐ लक्षाधारमनोमयाय नमः ॐ चतुर्लक्षजपप्रीतस्याय नमः ॐ चतुर्लक्षप्रकाशिताय नमः ॐ चतुरशीतिलक्षणाय नमः ॐ जीवानाय नमः ॐ देहसंस्थिताय नमः ॐ कोटिसूर्यप्रतीकाशाय नमः ॐ कोटिचन्द्रांशुनिर्मलाय नमः ॐ शिवानवाद्युष्कोट्याय नमः ॐ विनायकधुरन्धराय नमः ॐ सप्तकोटिमहामन्त्रमन्त्रिताभयधृतये नमः ॐ त्रयंशित्कोटिसुरश्रेणिके नमः ॐ प्रणताय नमः ॐ पादुकाय नमः ॐ अनन्तनामान्तश्रीं अनन्तानन्तसौख्यदाय नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं वरवरदाय विजयगणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानये स्वाहा।